मंत्र पुष्पम पेज नंबर 33 महानारायण उपनिषद फ्रॉम नसंद्री से तृष्टति रूपमस्य पेज नंबर 33 श्री गुरुभ्यो नमः हरि ओम सहनावतु सहनो भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसाभिक्लिप्तो येनं विदुरमृतास्ते भवन्ति अद्भ्यसम्भूतो हिरण्यगर्भ इत्यष्टो एष हि देव प्रदिशो नु सर्वा पूर्वो हि जातस्स ओ गर्भे अन्तः सविजायमान सजनिष्यमान प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तौत विश्वतस्पात् संबाहोभ्यां नमति संपतत्रैद्याव्या पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वाभुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगं सञ्च विचैकगं स होत प्रोतस्य विभो प्रजासु प्रतद्वोचे अमृतं नु विद्वान् गन्धर्वो नाम निहितं गुहासु त्रिणी पदा निहिता गुहासु यस्तद्वेदासवितु प्रीता सत् स नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतये ध्यामान्यभ्यैरयन्त परिद्यावा पृथिवीयन्ति सद्य परिलोकान् परिविदिश परिशुवः परिद्यावा पृथिवीयन्ति सद्य परिलोकान् परिदिश परिशुवः ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीमद् भगवद गीता पेज नंबर 14 प्रथम अध्याय फ्रॉम वर्सेस 31 टू द एंड ऑफ द चैप्टर पेज नंबर 14 ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणे वसुदेवसुतं देवं कंसचानूडमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं अर्जुन उवाच निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नु पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च
किंग नो राज्ये न गोविंद किंग भोगैर्जीविते न वा येषामर्थे कांक्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणं स्त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलः पुससुरा पौत्राः स्याला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतः किं नु महे कृते निहत्यधार्तराष्ट्रान्नः का प्रीतेस्याज्जनार्दन पापमेवाश्रयेदस्मान् अत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनस्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवर्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानाङ्कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैकुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारं अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनस्सङ्खे रथोपस्तौपाविशत् विसृज्य शशडं चापं शोकसंविघ्नमानसः एवमुक्त्वा अर्जुनस्सङ्खे रथोपस्तौपाविशत् विसृज्य शशडं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्नन्ति दिब्बैस्तवैः वेदैस्साङ्गपदक्रमोपनिषदै गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत्
श्री राम कृष्णार्पणमस्तु।